निलय सरोजहस्ते धवलतरं सुखगन्धमानशोभे भगवती हरिवल्लभे मनुङ्के त्रिभुवनमूर्ते करिप्रसिद्धमह्यं स्वा। ॐ दिग्धस्वे कनककुम्भमुखावसृष्टस्वरवाहिनि विमलचार्जलानुतां प्रातर्नमामि जगतं जननीमशेषलोकादिनाथकृणुमुताधिपुत्रीं स्वाहा। ॐ कमले कमलाच वल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गै अवलोकय मां किञ्चनानं प्रथमं पात्रमकृतं दयाय स्वाहा। ॐ स्तुवन्ते स्तुतिभिरमभिरुद्धं त्रयीमन्त्रमनुमातं रमां गुणाधिका गुरुतर भाग्यभागिन भवन्ति देवो विमदभाविदास स्वाहा। ॐ नमः शम्भवाय तमयो भवाय नमः शङ्कराय नमः नमः शिवाय शिवत्राय स्वाहा। ॐ नमस्ते रुद्रमन्योतोदैकमे नमः बाहुभ्यामुदरे नमः स्वाहा। ॐ जाते रुद्रशिवाधनुरघोरावावकाशिने तया नस्तन्वासन्तमया गिरिशन्ताभि साकशी स्वाहा। ॐ जामिकं गिरिशन्तास्ते विवर्गस्तवे शिवां गिरितदां गुरुमायिकुं श्रीः गुरुकं जगद स्वाहा।